स्तुतिर्ब्रह्मादीनाम् अपि तदवसन्नास्त्वयि गिरः अथा वाच्यः सर्वः स्वमतिपरिणामावधिगृणन् ममाप्येषस्तोत्रे हरनिरपवाद परिकरः अतीतं पन्थानं तव च महिमा वामनसयो अतत्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्मिता वाच परममृतं निर्मितवतः तव ब्रह्मन् किं वा अपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथनभूतेर्व्यवसिता तवैश्वर्यं यत्तत् जगदुदय रक्षा प्रलयकृत् त्रयीवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिम् विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः किमिह किङ्कायः स खलु किमुपायास्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वयनवसरतुस्तोहतधियः कुतर्कोऽयं कश्चित् मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादोऽप्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयीसाङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पात्रमिति च रुचीनां वैचित्र्यात् ऋजुकुटिलनानापथजुषाम् नृणामेको गम्यः त्वमसि पयसां अर्णव इव महोक्ष्य खट्वाङ्गं परशुरजिनं भास्वफणिनः कपालं चेतीयत् तव वरदतन्त्रोपकरणम् सुरास्तां तां वृद्धिं दधति तु भवद्भ्रूः